ओम श्री परमात्मने नमः। नवमोऽध्यायो विद्या राजगुह्ययुगो श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यद्ज्ञानमक्षसि शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् असद्दधानाः पुरुषा धर्मशास्त्र परन्तपम् अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मय्या ततमिदं सर्वं जगद्व्यक्तमूर्तिनां मत्स्थानि सर्वभूतानि न चाहं तस्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभुर्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारय सर्वभूतानि कौन्तेय प्रकृतिं चन्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विश्रुजाम्यहम् प्रकृतिं स्वामवष्टभ्यो विश्रुजामि पुनः पुनः भूतग्राममिमं कृष्णं मवसन्तकृतेर्वशात् न चो मां तानि कर्माणि निबध्नन्ति धनञ्जयम् उदासीनवदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवोजानन्ति मां मूढात्मानो चिन्तनमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोहासमोहकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं चितां महात्मानस्तु मां पार्थं दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः शोधाहमहमौषधं मन्त्रोऽहमहमिमज्योऽहमग्निरहं भूतं पितामहस्य जगतो माता धाता पितामहः नित्यं पवित्रमोङ्कार रक्षामजरुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुः प्रभवः प्रलयः स्थानं निधानं बीजमव्ययं तवाम्यहं वर्षं निगृह्णामि क्षुधामि च अमृतं चैव मृत्युश्च सरसत्ताहमर्जुनं त्रैविद्यामां समपापूतपापा यज्ञैरिष्ट्वा स्वर्गति प्रार्थयन्ति ते पुण्यमासाद्य सुरेन्द्रलोकमश्नुन्ति दिव्यान् दिविदेव भोगान् तीर्थं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमर्त्यलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ति अनन्याश्चिन्तयन्तो मां ये जनापत्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् देव्यान्यदेवता भक्ता यजन्ति सशयान्युताः तेऽपि मामेव कौन्तेय यजन्ति विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनां च स्तवन्ति ते जानन्ति देवव्रता देवान् पितॄन् जानन्ति पितृव्रताः भूतानि जानन्ति भूतेज्या यान्ति मज्जादिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिबहुतं अस्नामि प्रगतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्पश्यसि कौन्तेय तत्कुरु समदर्पणम् शुभाशुभफलैरेवं मुच्यसे कर्मबन्धनैः
संन्यासैकयुक्तात्मा विमुक्तो मामुपैष्यसि सम्मोहं सर्वभूतेषु न मे दृश्यस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सदुराचारो भजति मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मन् सश्रुच्छन्ति निगच्छति कन्ति अप्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यवाश्रित्य येऽपि स्युः पापजनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि चान्ति पराङ्गतिम् किं पुनर्ब्रह्मणाः पुण्यः भक्ता राजर्षयस्तथा अनित्यामसुखं लोकं इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मज्जाति मां नमस्कुरु मामे वैश्यसि जुगतीवोमात्मानं मत्परायणः इति श्रीमद्भागवते श्रीमद्भगवद्गीता श्रीब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगदर्शने नाम नवमोऽध्यायः। ओम श्री कृष्णाय